विष्णू घ्या. ओम विश्वं विष्णुर्चत्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभुतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो भावनो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिश्रुतः वसुर्वसुमना सत्य समात्मा समितः समः अमोघ पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः भाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघ शुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देशवपुः श्रीमान् अमेयात्मा महादृधु महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पतिः पुढं दादा मरीचिर्दमनो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभ सुतपा पद्मनाभ प्रजापतिः अमृत्य सर्वदृक्सिंह संदाता संधिमान् स्थिरः अजो दुर्मरणशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधिः अग्रणिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः सम्प्रमर्दनः अहं संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्ट कृच्छिचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः ऋषाहि ऋषभो विष्णुर्ऋषपर्वा ऋषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः
सुभुजो दुर्धरो वाग्मी महीन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः प्रकाशनः अजय ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्कर द्युतिः अमृतांशुद्भो भानुशशबिन्दुः सुरेश्वरः अंशदै जगतस्येतुः सत्यधर्म पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महाशनः अदृशो व्यक्तरूपश्च सहस्रजिदनन्तचित् इष्टो विशिष्ट शिष्टेष्ट शिखण्ड तो इनका नेटवर्क गेला बहुत है. नेट होईना काय हा ताई घ्या ना, इष्ट विशिष्ट परत घ्या. इष्टो विशिष्ट शिष्टेष्ट शिखंडी नहुषो ऋषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपानिधिरनिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कंद स्कंदधरो धुर्यो वरदो वायुवाहना वासुदेव भानुर आदिदेव पुरंदरः अशोकस्तारणस्तार शूर शौरि जनेश्वरः अनुकूल शतावर्त पद्मी पद्मनिभेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भ शरीरभृत् महर्दि रुद्धो रुद्धात्मा महाक्षो गरुडध्वजः अतुल शर्भो भीम समयज्ञो हविर्हरि सर्वलक्षण्य लक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमिताशनः उद्भव क्षोभणो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवा परर्दिः परमस्पष्टस्तुष्ट पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुजो महेज्यश्च क्रतुसत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्म सुघोष सुखद सुहृत् मनोहरी जितो क्रोधो मनोहरो जित क्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप् धर्मकृद्धर्मी सदसच्चरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्हात् सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधि क्षयोऽन्तकः
अजो महार स्वाभाव्यो जिता मित्र प्रमोदनः आनंदो नंदनो नंद सत्य धर्मातिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपद त्रिदशाध्यक्षो महाशृंगकृतान्तकृत् महावराहो गोविंद सुषेण कनकांगदी गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः वेदा सांगोजित कृष्णो धूर संकर्षणोच्युता वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खंड परशुर्दारुणो द्रविण प्रदा दिविस्पृक् दृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगस्साम निर्वाणं भेषजं संन्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभांग शांती दसरष्टा कुमुद कुवलेशया गहितो गोपतिर्गोप्ता ऋषभाक्षो ऋषप्रिया अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेम कुच्चिवः श्रीवत्सवक्षा श्रीवास श्रीपतां श्रीपति श्रीमान श्रीदश्रीश श्रीवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुर् अनीशः शाश्वतस्थिरः भूषयो भूषणो भूति विशोकशोकनाशनः अर्चिष्मान्नर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युग्नो मितविक्रमः कालनेमिनिहावीर शौरि शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशवपुर्विष्णु विरोनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तोतारण प्रियः पूर्णपुरयिता पुण्य पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भुतिः सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास भूतावासो वासुदेव सन्निवासुयामुनः सद्गति सत् भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एको नैकः सवक्कः किं यतत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्नो धृता क्षीरचलाश्रुता अमादिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो ऋषो धृतिधर सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः यतुर् चतुरात्मा चतुर्वेदविदेकपान् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंग सुतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्ननाभ सुलोचनः अर्को वाजसन शृंगी जयंत सर्वविजयी
सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जनः पावनो नीलः अमृतो अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृतः सुसिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो धुम्बरोऽश्वत्थः चाणुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिर्नघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत् अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अद्रुतः स्वद्रुतः स्वास्थः प्राङ्वंशो वंशवर्धनः भार भारभृत्कथितो योगी योगिशः सर्वकामदः आश्रमश्रवणश्रामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होर्ह प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हूतभुग्भोक्ता सुखदो नैकजो ग्रजा अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनोत्तमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्ति कृत्स्वस्ति स्वस्ति भृक् स्वस्ति दक्षिणः अरौद्रो कुण्डली चक्री विक्रम्युर्जितश्शासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अरौद्रकुण्डली अक्रूरपेशलो दक्षो दक्षिणक्षामिणौ वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशोद्दिशः अनादिभूर्भो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवपणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यग्नि यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानश्यामगायनः सामगायनः देवकी नन्दन स्रष्टा क्षितीशः पापनाशनः शङ्खवृन्नन्दकी चक्री शारङ्ग धन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः शङ्खवृन्नन्दकी चक्री शारङ्ग धन्वा गदाधरः रथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नमः इति। जय श्री कृष्ण। जय श्री कृष्ण। विमलते कासेट बोलिए दीदी। जय श्री कृष्ण। ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभूद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च
मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहो श्रीमान् केशवः पुरुषोत्तमः सर्वस्यर्वशिवस्थाणुर्भूतादिर्निधिव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्कराक्षो महासनः अनादिनिधनो दाता विधाता धातुरोत्तमः अप्रमेयो ऋषिकेश पद्मनाभो वरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभृतिस्त्रिकुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणदो प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श तज्ञ कृतरात्मवान् सुरेशरणं शर्म ईश्वरेता प्रजाभवः असंवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमे आत्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्तः समात्मा समितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयो निःशुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षः धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्विभुवश्चतुर्दंशश्चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनभो विजयो जेता विश्वयो पुनर्वसु उपेन्द्रो वामनप्रांशुरमोघः सुचिरुज्जितः अतीन्द्रः सङ्ग्रहः सर्गो कृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देशवपुः श्रीमान् अमेयात्मा महादिदुः महेश्वासो महीभर्ता श्रीनिवासस्तथाङ्गतिः अनिरुद्धः गोविन्दो गोविन्दावतिः मरीचितमनोहरः हिरण्यनाभसुतपा पद्मनाभ प्रजापतिः अमृतः सर्वगुप्सिंह संघाता सन्धिमा स्थिरा अजो दुर्मशनः शास्त्रा विश्रुतात्मा सुरार्या गुरु गुरुतमो धाम सत्य सत्य पराक्रमः निमिष निमिष सद्वि वाचस्पतिरुदारधिः अग्रणीर्ग्रामणी श्रीमान् न्यायो नीता समीरणः सहस्रमीश्वात्मा सहस्राक्षसहस्रपात् आवर्तमात्मा संवृत्तः सम्प्रमर्दनः असंवर्तको वह्निर् अनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वभुक् विभुः सत्कर्ता सत्कृतः साधु जैनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्युचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपश्रुतिविष्टप्रकाशनः ओजस्तेजो दुतिधर प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतंश
अमृतांशुद्भवो भानुश्च च बिन्दुः सुरेश्वरः औषधे जगतस्येतु सत्यधर्मपरात्मः भूतभव्यभवन्नाथ पवन पावनो नलः कामः कामकृत्कान्तः कामप्रदः प्रभुः युगादियुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रदिगनन्तजित् इष्टो विशिष्टशिष्टेश शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अचितप्रतितप्राण प्राणदो वासवानुजः अपानिधिरधिष्ठानं प्रमतः प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरश्चौरिर्जनेश्वरः अनुकूलश्च तावर्त पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलश्चर्भो भीम समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वृक्षरोहितो मार्गो हेतुर्दामोदरः स महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोगणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गृहा व्यवसायो व्यवस्थानस्थानस्थानदो ध्रुवः परदृक् परमस्पष्टस्पुष्टः रामो विरामो विरजो मार्गो नियो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राणद प्रणव क्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शन काल परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमि नक्षत्री क्षमक्षाम समीरणः यज्ञैर्जो महेजश्च यज्ञैर्जो महेजश्च क्रतुः सत्तं सताङ्गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सुखमः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारिणः स्वापनस्वशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकुद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्राशु विधाता कृतलक्षणः गवस्तनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवगुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभोक्ता कपीन्द्रो भूरि दक्षिणः सोमपमृतपः पुरजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दार्शाः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधि क्षयोऽन्तकः अजो महार्यसो स्वभाव्यो पितामित्र प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रीदशाध्यक्षो महाशङ्खकृतान्तकृत् महावराहो गोविन्द सुसेन कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः साङ्गोजितः कृष्णो गूढसङ्कर्षणोचितः करुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादिश्य सहिष्णु गतिसत्तमः कृतन्वा साम कृधन्वाखण्ड परशुरारुणो दहिनप्रदः दिविस्फुद सर्वदुर्व्यासो वाचस्पतिरयो निजः
तिसामासामगस्साम निर्वाणं देशजं दिश संन्यासकुच्चमशान्तो निष्ठा शान्तिपरायणं शुभाङ्गशान्तिदसृष्टा कुमुदकुलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्युवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतामरः श्रीधश्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमालुकत्रयाशयः स्वच्छ संवशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्न संशयः उदीर्णः सर्वतक्षक्षुर् अनिशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः साक्षोकनाशनः अर्चिस्मानर्चित कुंभो शुद्धात्मा विशोधनः अनिरुद्धो प्रतिरुत प्रद्युम्नो मित विक्रमः कालनेमिनिहा वीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशहारिः कामदेव कामपालक कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकुद् ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद् ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रमतु महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रिय स्तोत्र स्तुति स्तोतारण प्रियः पूर्ण पूर्णयिता पुण्य पुण्य कीर्तिरनामयः मनोजवतीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवास सुयामुनः भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोतापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः यतत्पद्मनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो धृताशीर्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकद सुमेधामेतजो धन्यः सत्यमेधाधराधरः तेजो वशोदतिधर सर्वशस्त्रां बतामरः प्रग्रहो निग्रहो व्यग्रो नेत्रशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्युगश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगस्तु तंतु स्तंतु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्धवो सुंदर सुंदो रत्मनाभः सुलोचनः अर्को वाजसन शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः मुदकुन्दरकुन्द पर्जन्य पावनो नलः अमृतांशो मृतभो वपुः सर्वज्ञ सर्वतोमुखः सुरवस्तुरतसिद्ध शत्रुजिच्चत्रुतापनः न क्रोधो दुम्बरो श्वस्तचाणुरान्ध्रनिषूदनः सहस्रांशी सप्तजीव सप्तैधा सप्तवाहनः अमूर्तिर्नभो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहस्पृशः स्थूलो गुणगुणिन् गुणो महान् अदुतः सदुतः स्वाश्च प्राग्वंशो वंशवर्धनः भारत भारभृत्कथितो योगी योगी सर्वकामदः अश्रमश्रमण क्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः पराजितः सर्वसो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्य सत्यधर्मपरायणः
अभिप्राय प्रियकृत प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचित विभुः रविर्विरोचन सूर्य सविता रविलोचनः अनन्तो हुतबुद्भोक्ता सुखदो नैकजो व्रजः अनिर्विण्ण सदा महर्षि लोकाधिष्ठानमद्भुतः सनातनं कपिल कपिलो व्ययः स्वस्ति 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 दक्षिणः रुद्रकुण्डली चक्री विक्रम शासनः शब्दातिक शब्द स शिशिरशर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणो वरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारण दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवन पर्यवस्थितः अनन्तरूपोऽनन्तश्रीहितमं निरुपयभयापहः चतुरस्रो गभीरात्मा विदुषो यादिशो दिशः अनि अनादिर्भुर्भुवो लक्ष्मी सुचिरो सुविरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पः सप्रजाग्रहः उद्भगः सप्तताचार प्राणद प्रणवपनः प्रमाणं प्राणनिलय प्राणदुत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृद्यज्ञ यज्ञ यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानस्सामगायनः देवकी नन्दनः सृष्टा क्षितिशः पापनाशनः शङ्खभृङ्नन्दकी चक्री शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभः शङ्खभृङ्नन्दकी चक्री शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहृणायुधः ॐ सर्वप्रहृणायुध ॐ नमः इति जय श्री कृष्ण सर्वांना. खूप छान झाला पाठ. एकच 2 मिनिटं शिल्लक राहिले. परत मीटिंग सुरू करूया. आणि उर्मिला ताई दिसत नाही आहेत. सेजल ताई त्या पण नाही आहेत. अरे बापरे. ठीक आहे, बघूया. जो कोणी असेल त्याच्यापासून सुरुवात करूया. जय श्री कृष्ण सर्वांना.